श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्यस्यां मालिकायाम् अद्यतनश्लोकः अत्र युष्माकं पुरतः विद्यते। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातन्तपोनिधिम्। एतस्य श्लोकस्य पदच्छेदः एवमस्ति। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रम् अकल्मषं पराशरात्मजं पराशर आत्मजं वन्दे शुकतातं तपोनिधिम्। अर्थानुगुणम् एतस्य श्लोकस्य अन्वयं पश्यामः। वसिष्ठनप्तारं शक्तेः पौत्रं पराशरात्मजं शुकतातम् अकल्मषं तपोनिधिं व्यासं वन्दे। एतस्य अयं भावः अत्र विद्यते। संस्कृतभाषया एव जानीमः भावार्थम्। अहं व्यासं वन्दे, व्यासमहर्षिम् अहं नमामि। वेदव्यासः इति प्रख्यातः विद्यते। सः महाभारतस्य 18 पुराणानां कर्ता। वेदव्यासः यः अस्ति तम् अहं नमामि। सः कीदृशः अस्ति? सः वसिष्ठस्य नप्ता, पौत्रस्य पुत्रः। वसिष्ठस्य नप्ता अस्ति एषः। शक्तेः पौत्रः वर्तते। शक्तिमहर्षेः पुत्रस्य पुत्रः पौत्रः। पौत्रस्य पुत्रः भवति नप्ता। तर्हि वसिष्ठस्य नप्ता अस्ति वेदव्यासः, शक्तेः पौत्रः अस्ति, पराशरस्य पुत्रः अस्ति, पुनश्च शुकस्य तातः अथवा पिता अस्ति। तादृशः अत्यन्तपवित्रः वर्तते, अत्यन्तशुद्धः अकल्मषः परमपवित्रः वर्तते वेदव्यासः। स च तपोनिधिः अस्ति। तपः एव निधिः यस्य, तादृशः तपोनिधिः वेदव्यासः महान् अस्ति। तं वेदव्यासं व्यासमहर्षिम् अहं नमामि, प्रणमामि इति एतस्य भावार्थः। अयं श्लोकः अनुष्टुप् छन्दसि विद्यते। एकवारं गायाम। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातन्तपोनिधिम्। एतस्य श्लोकस्य कण्ठपाठं कुर्वन्तु। पुनश्च अन्यं श्लोकं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं शुभमस्तु। धन्यवादः।